मये खलु तत्र कर्तमाक्षो भवस्तदीयवाचा कृतसर्गरसो द्रुतसर्गरसोनिसर्गरम्यं भगवं स्वामयुतं समासिषेवे कृष्णा गरुडोपरिकालमेघकम्रं विलसत्केलिसरोजपाणिपद्मम् हसितोल्लसिताननं विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय कृष्णा स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयतां नवापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः कृष्णा समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्टः समगर्दममागतिप्रतीक्षम् कृष्णा मनोपहृतां च देवहूतिं तरुणीरत्नमवाप्यकर्दमोऽसौ भवदर्चननिर्वृतोऽपि तस्यां दृढशुश्रूषणया ददौ प्रसादम् कृष्ण स पुनस्त्वदुपासनप्रभावात् दयता कामकृते कृते विमाने वनिताकुलसंकुले नवात्मा व्यहरद्देवपथेषु देवहूत्या कृष्णा शतवर्षमतव्यतीत्यसोऽयं नवकन्याः समवाप्यकन्यरूपाः वनयानसमुद्यतोऽपि कान्ता हितकृत्वज्जनोत्सुकान्यवात्सीकृष्णा निजभर्तृगिरा भवन्निषेवा निरतायामथ देवदेवहूत्यां कपिलस्त्वमजा यथा प्रतयिष्यन् कृष्णा प्रसन्ने, मत सर्वस्वमुपाधिसं कपिलात्मक कपिलात्मकवायुमन्दिरे त्वरितं त्वं परिपाहि मां गदौघात् कृष्णा कपिलोपाक्षनमोन पद्नागो दशकं समाप्तं हरे कृष्ण